ओम नमो भगवते वासुदेवाय। आज हम आपको भगवान श्री कृष्ण के 24 अवतारों के नाम बताएंगे। इन नामों का जप करने वाले मनुष्य के भीतर पाप नहीं रहता। वह 1 करोड़ गोदान, 100 अश्वमेध यज्ञ और 1000 कन्यादान का फल प्राप्त करता है। अमावस्या, पूर्णिमा और एकादशी तिथि को या प्रतिदिन शाम को, प्रातः और दोपहर के समय इन नामों का स्मरण पूर्वक जप करता है, उस पुरुष को संपूर्ण पापों से मुक्ति मिलती है। तो हम आपको बताने जा रहे हैं, वो भगवान श्री कृष्ण के नाम इस प्रकार हैं। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं, गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं, पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं, गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं, विश्वरूपं वासुदेवं रामं नारायणं हरिं, दामोदरं श्रीधरं च वेदाङ्गं, गरुडध्वजम् अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं, गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं, पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं, गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं, विश्वरूपं वासुदेवं रामं नारायणं हरिं, दामोदरं श्रीधरं च वेदाङ्गं, गरुडध्वजम् अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं, गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं, पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं, गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं, विश्वरूपं वासुदेवं रामं नारायणं हरिं, दामोदरं श्रीधरं च वेदाङ्गं, गरुडध्वजम् अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं, गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं, पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं, गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं, विश्वरूपं वासुदेवं रामं नारायणं हरिं, दामोदरं श्रीधरं च वेदाङ्गं, गरुडध्वजम् अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं, गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं, पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं, गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं, विश्वरूपं वासुदेवं रामं नारायणं हरिं, दामोदरं श्रीधरं च वेदाङ्गं, गरुडध्वजम् अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं, गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं, पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं, गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं, विश्वरूपं वासुदेवं रामं नारायणं हरिं, दामोदरं श्रीधरं च वेदाङ्गं, गरुडध्वजम् अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं, गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं, पद्मनाभं। सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं। हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं। वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं। हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं श्रीकृष्ण गोपालं जप्तो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं श्रीकृष्ण गोपालं जप्तो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं श्रीकृष्ण गोपालं जप्तो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं श्रीकृष्ण गोपालं जप्तो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं श्रीकृष्ण गोपालं जप्तो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं श्रीकृष्ण गोपालं जप्तो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं श्रीकृष्ण गोपालं जप्तो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं श्रीकृष्ण गोपालं जप्तो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं। वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्णगोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्णगोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्णगोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्णगोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्णगोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्णगोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्णगोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्णगोपालं जपतो नास्ति पातकम्। मत्स्यं। कूर्मं वाराहं च वामनं च जनार्दनं। गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं। पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं। गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं। विश्वरूपं वासुदेवं रामं नारायणं हरिं। दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं। गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं। पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं। गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं। विश्वरूपं वासुदेवं रामं नारायणं हरिं। दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं। गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं। पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं। गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं। विश्वरूपं वासुदेवं रामं नारायणं हरिं। दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं। गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं। पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं। गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं। विश्वरूपं वासुदेवं रामं नारायणं हरिं। दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं। गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं। पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं। गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं। विश्वरूपं वासुदेवं रामं नारायणं हरिं। दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं। गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं। पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं। गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं। विश्वरूपं वासुदेवं रामं नारायणं हरिं। दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं। गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं। पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं। गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं। विश्वरूपं वासुदेवं रामं नारायणं हरिं। दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं। गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं। पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं। गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं। विश्वरूपं वासुदेवं रामं नारायणं हरिं। दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं श्रीकृष्णगोपालं जप्तो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं श्रीकृष्णगोपालं जप्तो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं श्रीकृष्णगोपालं जप्तो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं श्रीकृष्णगोपालं जप्तो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं श्रीकृष्णगोपालं जप्तो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं श्रीकृष्णगोपालं जप्तो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं श्रीकृष्णगोपालं जप्तो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजम् अनन्तं श्रीकृष्णगोपालं जप्तो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं। वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं। कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं। दामोदरं श्रीधरं च वेदांगं गरुडध्वजं अनंतं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजं अनंतं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजं अनंतं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजं अनंतं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजं अनंतं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजं अनंतं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजं अनंतं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजं अनंतं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं। वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्ण गोपालं जपतो नास्ति पातकम्। मत्स्यं। कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्णगोपालं जपतो नास्ति पातकम्। मत्स्यं कूर्मं वाराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमाल्यं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गं गरुडध्वजं अनन्तं श्रीकृष्णगोपालं जपतो नास्ति पातकम्।